ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। ओके, द्वितीयोऽध्यायः, मध्यमचरित्रं, shloka number 1 to shloka number 25. ॐ अस्य मध्यमचरित्रस्य। ॐ अस्य मध्यमचरित्रस्य। ॐ अस्य मध्यमचरित्रस्य। ॐ अस्य मध्यमचरित्रस्य। विष्णुर्ऋषिः। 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 महालक्ष्मीर्देवता। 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 उष्णिक्छन्दः। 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 शाकम्भरी शक्तिः। शाकम्भरी शक्तिः। शाकम्भरी शक्तिः। शाकम्भरी शक्तिः। दुर्गा बीजम्। दुर्गा बीजम्। दुर्गा बीजम्। दुर्गा बीजम्। वायुस्तत्त्वम्। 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 यजुर्वेदस्वरूपम्। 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 महालक्ष्मीप्रीत्यर्थम्। महालक्ष्मी प्रीत्यर्थम्। श्री महालक्ष्मी प्रीत्यर्थम्। श्री महालक्ष्मी प्रीत्यर्थम्। अर्थार्थे जपे विनियोगः। अर्थार्थे जपे विनियोगः। अर्थार्थे जपे विनियोगः। अर्थार्थे जपे विनियोगः। ध्यानम्। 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 अक्षस्रक्। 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 परशुगदेषु। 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 कुलिशं पद्मम्। कुलिशं पद्मं। कुलिशं पद्मं। कुलिशं पद्मं। धनुः कुण्डिकाम्। धनुः कुण्डिकां। धनुः कुण्डिकां। धनुः कुण्डिकाम्। फुल् लैन्। अक्षस्रक् परशुगदेषु कुलिशं पद्मं धनुः कुण्डिकाम्। अक्षस्रक् परशु गदेषु कुलिशं पद्मं धनुः कुण्डिकाम्। अक्षस्रक् परशु गदेषु कुलिशं पद्मं धनुः कुण्डिकाम्। अक्षस्रक् परशुं गदेषु कुलिशं पद्मं धनुः कुण्डिकाम्। दण्डं शक्तिमसिम्। दण्डं शक्तिमसिं। दण्डं शक्तिमसिं। दण्डं शक्तिमसिं। छचर्मजलजम्। चर्मजलजं। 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 घण्टां सुराभाजनम्। घण्टां सुराभाजनं। घण्टां सुराभाजनं। घण्टां सुराभाजनं। फुल् लैन्। दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनम्। दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनं। दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनं। दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनम्। शूलं पाशसुदर्शने च। शूलं पाशसुदर्शने च, शूलं पाशसुदर्शने च, शूलं पाशसुदर्शने च। दधतीं हस्तैः प्रवालप्रभाम्। दधतीं हस्तैः प्रवालप्रभाम्, दधतीं हस्तैः प्रवालप्रभाम्, दधतीं हस्तैः प्रवालप्रभाम्। Full line. शूलं पाशसुदर्शने च दधतीं हस्तैः प्रवालप्रभाम्। शूलं पाशसुदर्शने च दधतीं हस्तैः प्रवालप्रभाम्, शूलं पाशसुदर्शने च दधतीं हस्तैः प्रवालप्रभाम्, शूलं पाशसुदर्शने च दधतीं हस्तैः प्रवालप्रभाम्। सेवे सैरिभ। सेवे सैरिभ, सेवे सैरिभ, सेवे सैरिभ। मर्दिनीं। मर्दिनीं, मर्दिनीं, मर्दिनीं। इह महालक्ष्मीं। इह महालक्ष्मीं, इह महालक्ष्मीं, इह महालक्ष्मीं। सरोजस्थिताम्। सरोजस्थितां, सरोजस्थितां, सरोजस्थिताम्। Full line. सेवे सैरिभमर्दिनीम् इह महालक्ष्मीं सरोजस्थिताम्। सेवे सैरिभमर्दिनीम् इह महालक्ष्मीं सरोजस्थिताम्, सेवे सैरिभमर्दिनीम् इह महालक्ष्मीं सरोजस्थिताम्, सेवे सैरिभमर्दिनीम् इह महालक्ष्मीं सरोजस्थिताम्। ॐ ह्रीं ऋषिरुवाच। ॐ ह्रीं ऋषिरुवाच, ॐ ह्रीं ऋषिरुवाच, ॐ ह्रीं ऋषिरुवाच। देवासुरमभूत्युद्धम्। देवासुरमभूद्युद्धम्, देवासुरमभूद्युद्धम्, देवासुरमभूद्युद्धम्। पूर्णमब्दशतं पुरा। पूर्णमब्दशतं पुरा, पूर्णमब्दशतं पुरा, पूर्णमब्दशतं पुरा। महिषे सुराणामधिपे। महिषे सुराणामधिपे, महिषे सुराणामधिपे, महिषे सुराणामधिपे। देवानां च पुरन्दरे। देवानां च पुरन्दरे, देवानां च पुरन्दरे, देवानां च पुरन्दरे। तत्रासुरैर्महावीर्यैर्। तत्रासुरैर्महावीर्यैर्, तत्रासुरैर्महावीर्यैर्, तत्रासुरैर्महावीर्यैर्। देवसैन्यं पराजितम्। देवसैन्यं पराजितं, देवसैन्यं पराजितं, देवसैन्यं पराजितम्। जित्वा च सकलान् देवान्। जित्वा च सकलान् देवान्, जित्वा च सकलान् देवान्, जित्वा च सकलान् देवान्। इन्द्रो भून्महिषासुरः। इन्द्रो भून्महिषासुरः, इन्द्रो भून्महिषासुरः, इन्द्रो भून्महिषासुरः। ततः पराजिता देवाः। ततः पराजिता देवाः, ततः पराजिता देवाः, ततः पराजिता देवाः। Here visarga is followed by a pa, so the sound will be devaf when you join the entire sentence. पद्मयोनिं प्रजापतिम्। पद्मयोनिं प्रजापतिम्। पद्मयोनिं प्रजापतिम्। पद्मयोनिं प्रजापतिम्। पुरस्कृत्य गतास्तत्र। पुरस्कृत्य गतास्तत्र। पुरस्कृत्य गतास्तत्र। पुरस्कृत्य गतास्तत्र। यत्रेष गरुडध्वजौ। यत्रेष गरुडध्वजौ। यत्रेष गरुडध्वजौ। यत्रेष गरुडध्वजौ। यथा वृत्तं तयोस्तद्वन्। यथा वृत्तं तयोस्तद्वन्। यथा वृत्तं तयोस्तद्वन्। यथा वृत्तं तयोस्तद्वन्। महिषासुरचेष्टितम्। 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 त्रिदशाः कथयामासुर्। त्रिदशाः कथयामासुर्। त्रिदशाः कथयामासुर्। त्रिदशाः कथयामासुर्। देवाभिभव विस्तरम्। देवाभिभव विस्तरम्। देवाभिभव विस्तरम्। देवाभिभव विस्तरम्। सूर्येन्द्राग्। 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 न्यनिलेन्दूनां। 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 यमस्य वरुणस्य च। यमस्य वरुणस्य च। यमस्य वरुणस्य च। यमस्य वरुणस्य च। अन्येषां चाधिकारान् स। अन्येषां चाधिकारान् स। अन्येषां चाधिकारान् स। अन्येषां चाधिकारान् स। स्वयमेवाधितिष्ठति। स्वयम् एवाधितिष्ठति। स्वयम् एवाधितिष्ठति। स्वयम् एवाधितिष्ठति। स्वर्गान् निराकृताः सर्वे। स्वर्गान् निराकृताः सर्वे। स्वर्गान् निराकृताः सर्वे। स्वर्गान् निराकृताः सर्वे। तेन देवगणा भुवि। तेन देवगणा भुवि। तेन देवगणा भुवि। तेन देवगणा भुवि। विचरन्ति यथा मर्त्या। विचरन्ति यथा मर्त्या। विचरन्ति यथा मर्त्या। विचरन्ति यथा मर्त्या। महिषेण दुरात्मना। महिषेण दुरात्मना। महिषेण दुरात्मना। महिषेण दुरात्मना। एतद्वः कथितं सर्वम्। एतद्वः कथितं सर्वम्। एतद्वः कथितं सर्वम्। एतद्वः कथितं सर्वम्। अमरारिविचेष्टितम्। अमरारि विचेष्टितम्। अमरारि विचेष्टितम्। अमरारि विचेष्टितम्। शरणं च प्रपन्नास्मो। शरणं वः प्रपन्नास्मो। शरणं वः प्रपन्नास्मो। शरणं वः प्रपन्नास्मो। वधस्तस्य विचिन्त्यताम्। वधस्तस्य विचिन्त्यताम्। वधस्तस्य विचिन्त्यताम्। वधस्तस्य विचिन्त्यताम्। इत्थं निशम्य देवानाम्। इत्थं निशम्य देवानाम्, इत्थं निशम्य देवानाम्, इत्थं निशम्य देवानाम्। वचांसि मधुसूदनः। वचांसि मधुसूदनः, वचांसि मधुसूदनः, वचांसि मधुसूदनः। चकारकोपं शम्भुश्च। चकारकोपं शम्भुश्च, चकारकोपं शम्भुश्च, चकारकोपं शम्भुश्च। भ्रुकुटीकुटिलाननौ। भ्रुकुटीकुटिलाननौ, भ्रुकुटीकुटिलाननौ, भ्रुकुटीकुटिलाननौ। ततोऽतिकोपपूर्णस्य। ततोऽतिकोपपूर्णस्य, ततोऽतिकोपपूर्णस्य, ततोऽतिकोपपूर्णस्य। चक्रिणो वदनात्ततः। चक्रिणो वदनात् ततः, चक्रिणो वदनात् ततः, चक्रिणो वदनात् ततः। निश्चक्राममहत्तेजो। निश्चक्राममहत्तेजो, निश्चक्राममहत्तेजो, निश्चक्राममहत्तेजो। ब्रह्मणः शङ्करस्य च। ब्रह्मणः शङ्करस्य च, ब्रह्मणः शङ्करस्य च, ब्रह्मणः शङ्करस्य च। अन्येषां चैव देवानाम्। अन्येषां चैव देवानाम्, अन्येषां चैव देवानाम्, अन्येषां चैव देवानाम्। चक्रादीनां शरीरतः। शक्रादीनां शरीरतः, शक्रादीनां शरीरतः, शक्रादीनां शरीरतः। निर्गतं सुमहत्तेजस्। निर्गतं सुमहत्तेजस्, निर्गतं सुमहत्तेजस्, निर्गतं सुमहत्तेजस्। तच्चैक्यं समगच्छत। तच्चैक्यं समगच्छत, तच्चैक्यं समगच्छत, तच्चैक्यं समगच्छत। अतीव तेजसः कूटम्। अतीव तेजसः कूटम्, अतीव तेजसः कूटम्, अतीव तेजसः कूटम्। ज्वलन्तमिव पर्वतम्। ज्वलन्तमिव पर्वतम्, ज्वलन्तमिव पर्वतम्, ज्वलन्तमिव पर्वतम्। ददृशुस्ते सुरास्तत्र। ददृशुस्ते सुरास्तत्र, ददृशुस्ते सुरास्तत्र, ददृशुस्ते सुरास्तत्र। ज्वालाव्याप्तदिगन्तरम्। ज्वालाव्याप्तदिगन्तरम्, ज्वालाव्याप्तदिगन्तरम्, ज्वालाव्याप्तदिगन्तरम्। अतुलं तत्र तत्तेजस्। अतुलं तत्र तत्तेजस्, अतुलं तत्र तत्तेजस्, अतुलं तत्र तत्तेजस्। Here Visarga is again followed by the letter Sa, Saraswati Sa. So the Visarga changes into is sound. Tejas, it goes like that. Sarvadeva Sharirajam. Sarvadeva Sharirajam. Sarvadeva Sharirajam. Sarvadeva Sharirajam. Ekastham tadabhun nari. Ekastham tadabhun nari. Ekastham tadabhun nari. एकस्थं तदभून्नारी व्याप्तलोकत्रयं त्विषा। व्याप्तलोकत्रयं त्विषा व्याप्तलोकत्रयं त्विषा व्याप्तलोकत्रयं त्विषा। यदभूच्छाम्भवं तेजस् यदभुच्छाम्भवं तेजस् यदभुच्छाम्भवं तेजस् यदभुच्छाम्भवं तेजस् तेनाजायत तन्मुखम्। तेनाजायत तन्मुखं तेनाजायत तन्मुखं तेनाजायत तन्मुखम्। यां येन चाभवन् केशा याम्येन चाभवन् केशा याम्येन चाभवन् केशा याम्येन चाभवन् केशा। बाहवो विष्णुतेजसा। बाहवो विष्णुतेजसा बाहवो विष्णुतेजसा बाहवो विष्णुतेजसा। सौम्येन स्तनयोर्युग्मम्। सौम्येन स्तनयोर्युग्मम् सौम्येन स्तनयोर्युग्मम् सौम्येन स्तनयोर्युग्मम्। मद्यं चैन्द्रेण चाभवत्। मध्यं चैन्द्रेण चाभवत् मध्यं चैन्द्रेण चाभवत् मध्यं चैन्द्रेण चाभवत्। वारुणेन च जङ्घोरु। वारुणेन च जङ्घोरु वारुणेन च जङ्घोरु वारुणेन च जङ्घोरु। नितम्भस्तेजसा भुवः। नितम्बस्तेजसा भुवः नितम्बस्तेजसा भुवः नितम्बस्तेजसा भुवः। ब्रह्मणस्तेजसा पादौ। ब्रह्मणस्तेजसा पादौ ब्रह्मणस्तेजसा पादौ ब्रह्मणस्तेजसा पादौ। तदङ्गुल्योऽर्कतेजसा। तदङ्गुल्योऽर्कतेजसा तदङ्गुल्योऽर्कतेजसा तदङ्गुल्योऽर्कतेजसा। वसूनां च कराङ्गुल्यः। वसूनां च कराङ्गुल्यः वसूनां च कराङ्गुल्यः वसूनां च कराङ्गुल्यः। कौबेरेणे च नासिका। कौबेरेण च नासिका कौबेरेण च नासिका कौबेरेण च नासिका। तस्यास्तु दन्ताः सम्भूताः। तस्यास्तु दन्ताः सम्भूताः तस्यास्तु दन्ताः सम्भूताः। तस्यास्तु दन्ताः सम्भूताः। प्राजापत्येन तेजसा। प्राजापत्येन तेजसा प्राजापत्येन तेजसा प्राजापत्येन तेजसा। नयनत्रितयं जज्ञे। नयनत्रितयं जन्ये नयनत्रितयं जन्ये नयनत्रितयं जन्ये। जज्ञे। जज्ञे सॉरी जज्ञे नयनत्रितयं जज्ञे नयनत्रितयं जज्ञे नयनत्रितयं जज्ञे। तथा पावकतेजसा। तथा पावकतेजसा तथा पावकतेजसा तथा पावकतेजसा। भ्रुवौ च सन्ध्ययोस्तेजस्। भ्रुवौ च सन्ध्ययोस्तेजस्। भ्रुवौ च सन्ध्ययोस्तेजस्। भ्रुवौ च सन्ध्ययोस्तेजस्। So here the visarga is followed by the letter shra. So sandhyayo, it goes along with however is the suffix to the next following letter, those properties go into this visarga. Tejashra, tejashravana, it goes like that. So bruvau cha sandhyayos tejash shravana vanilasya cha. भ्रुवौ च सन्ध्ययोस्तेजः श्रवणावनिलस्य च। भ्रुवौ च सन्ध्ययो तेजः श्रवणावनिलस्य च। भ्रुवौ च सन्ध्ययोस्तेजः श्रवणावनिलस्य च। अन्येषां चैव देवानां। अन्येषां चैव देवानाम्। अन्येषां चैव देवानाम्। अन्येषां चैव देवानां। सम्भवस्तेजसां शिवा। सम्भवस्तेजसां शिव। सम्भवस्तेजसां शिव। सम्भवस्तेजसां शिव। ततः समस्तदेवानां। ततः समस्तदेवानां। ततः समस्तदेवानां। ततः समस्तदेवानां। तेजोराशिसमुद्भवाम्। तेजोराशिसमुद्भवां। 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 तां विलोक्य मुदं प्रापुर्। तां विलोक्य मुदं प्रापुर्। तां विलोक्य मुदं प्रापुर्। तां विलोक्य मुदं प्रापुर्। अमरा महिषार्दिताः। अमरा महिषार्दिताः। अमरा महिषार्दिताः। अमरा महिषार्दिताः। ततो देवा ददुस्तस्यै। ततो देवा ददुस्तस्यै। ततो देवा ददुस्तस्यै। ततो देवा ददुस्तस्यै। स्वानि स्वान्यायुधानि च। स्वानि स्वान्यायुधानि च। स्वानि स्वान्यायुधानि च। स्वानि स्वान्यायुधानि च। शूलं शूलाद्विनिष्कृष्य। शूलं शूलाद् विनिष्कृष्य। शूलं शूलाद् विनिष्कृष्य। शूलं शूलाद् विनिष्कृष्य। दधौ तस्यै पिनाकदृक्। ददौ तस्यै पिनाकधृक्। ददौ तस्यै पिनाकधृक्। ददौ तस्यै पिनाकधृक्। चक्रं च दत्तवान् कृष्णः। चक्रं च दत्तवान् कृष्णः। चक्रं च दत्तवान् कृष्णः। चक्रं च दत्तवान् कृष्णः। समुत्पाट्य स्वचक्रतः। समुत्पाट्य स्वचक्रतः। समुत्पाट्य स्वचक्रतः। समुत्पाट्य स्वचक्रतः। शङ्खं च वरुणः शक्तिम्। शङ्खं च वरुणः शक्तिं। शङ्खं च वरुणः शक्तिं। शङ्खं च वरुणः शक्तिं। ददौ तस्यै हुताशनः। ददौ तस्यै हुताशनः। ददौ तस्यै हुताशनः। ददौ तस्यै हुताशनः। मारुतो दत्तवांश्चापम्। मारुतो दत्तवांश्चापं। मारुतो दत्तवांश्चापं। मारुतो दत्तवांश्चापं। बाणपूर्णे तते शुधि। बाणपूर्णे थते शुधि। बाणपूर्णे तथेषुधि बाणपूर्णे तथेषुधि। वज्रमिन्द्रः समुत्पाट्य। वज्रमिन्द्रः समुत्पाट्य वज्रमिन्द्रः समुत्पाट्य वज्रमिन्द्रः समुत्पाट्य। कुलिशादमराधिपः। कुलिशादमराधिपः कुलिशादमराधिपः कुलिशादमराधिपः। दधौ तस्यै सहस्राक्षो। ददौ तस्यै सहस्राक्षो ददौ तस्यै सहस्राक्षो ददौ तस्यै सहस्राक्षो। घण्टामैरावताद्गजात्। घण्टामैरावताद् गजात् घण्टामैरावताद् गजात् घण्टामैरावताद् गजात्। कालदण्डाद्यमो दण्डम्। कालदण्डाद्यमो दण्डम् कालदण्डाद्यमो दण्डम् कालदण्डाद्यमो दण्डम्। पाशं चाम्बुपतिर्दधौ। पाशं चाम्बुपतिर्ददौ पाशं चाम्बुपतिर्ददौ पाशं चाम्बुपतिर्ददौ। प्रजापतिश्चाक्षमालाम्। प्रजापतिश्चाक्षमालां प्रजापतिश्चाक्षमालां प्रजापतिश्चाक्षमालां। ददौ ब्रह्मा कमण्डलुम्। दधौ ब्रह्मा कमण्डलुं ददौ ब्रह्मा कमण्डलुं ददौ ब्रह्मा कमण्डलुम्। समस्तरोमकूपेषु। समस्तरोमकूपेषु समस्तरोमकूपेषु समस्तरोमकूपेषु। निजरश्मीन् दिवाकरः। निजरश्मीन् दिवाकरः निजरश्मीन् दिवाकरः निजरश्मीन् दिवाकरः। कालश्च दत्तवान् खड्गम्। कालश्च दत्तवान् खड्गम् कालश्च दत्तवान् खड्गम् कालश्च दत्तवान् खड्गम्। तस्यै चर्म च निर्मलम्। तस्यै चर्म च निर्मलम् तस्यै चर्म च निर्मलम् तस्यै चर्म च निर्मलम्। क्षीरोदश्चामलं हारम्। क्षीरोदश्चामलं हारं क्षीरोदश्चामलं हारं क्षीरोदश्चामलं हारम्। अजरे च तताम्बरे। अजरे च तथाम्बरे अजरे च तथाम्बरे अजरे च तथाम्बरे। Thank you. Om Shri जगदम्बार्पणमस्तु। ॐ श्री जगदम्बार्पणमस्तु। श्री गुरुभ्यो नमः।